श्री भगवान पार्श्वनाथ स्तोत्र। तमाल नीलै सधनुस्तडिद्गुणै प्रकीर्ण भीमा शनिवायुवृष्टिभिः बलाहकैर्वैर्वशैरुपद्रतो महामनायो न चचालयो गतः बृहत्फणामण्डलमण्डपेन यः स्फुरत्तडित्पिङ्गरुचोऽपि सर्गिणम् जुगुः नागो धरणोधराधरम् विरागसन्ध्यातडिदम्बुदो यथा स्वयोगनिस्त्रिश्य निशातधारया निशातयो दुर्जयमोहविद्विषम् आवापदार्हन्त्यमचिन्त्यमद्भुतम् त्रिलोकपूजातिशयास्पदम् पदम् यमीश्वरं वीक्ष्य विधूतकल्मषम् तपोधनास्तेऽपि तथा बभूषवः वनौकशः स्वश्रमवन्द्यबुद्धयः क्षमोपदेशं शरणं प्रपेदिरे स सत्यविद्या तपसां प्रणायकः समग्रधीरुग्रकुलाम्बुरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमित्यापतदृष्टिविभ्रमः।